ॐ श्री गणेशाय नमः। अथ श्रीदेवी चतुष्षष्ट्युपचार पूजास्तोत्रम्। उषसि मागधमङ्गलगायनैः झटिति जागृहि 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 अतिकृपार्द्रकटाक्षनिरीक्षणैः जगदिदं जगदम्ब सुखीकुरु। कनकमयवितर्दिशोभमानं दिशि दिशि पूर्णसुवर्णकुम्भयुक्तं मणिमयमण्टपमध्यमे हि मातः मयि कृपयाशु समर्चनं ग्रहीतुम्। कनककलशशोभमानशीर्षं जलधरलम्बिसमुल्लसत्पताकं भगवति तव सन्निवासहेतोः मणिमयमन्दिरमेतदर्पयामि। तपनीयमयी सुतूलिका कमनीया मृदुलोत्तरच्छदा नवरत्नविभूषिता मया शिबिकेयं जगदम्बतीर्पिता। कनकमयवितर्दि स्थापिते तूलिकाढये विविधकुसुमकीर्णे कोटिबालार्कवर्णे भगवति रमणीये रत्नसिंहासनेऽस्मिन् उपविशपदयुग्मं हेमपीठे निधाय। मणिमौक्तिकनिर्मितं महान्तं कनकस्तम्भचतुष्टयेन युक्तं कमनीयतमं भवानि तुभ्यं नवमुल्लोचमहं समर्पयामि। दूर्वया सरसिजान्वितवेष्णुक्रान्तया च सहितं कुसुमाढ्यं पद्मयुग्मसदृशे पदयुग्मे पाद्यमेतदुररीकुरु मातः। गन्धपुष्पयवसर्षपदूर्वा संयुतं तिलकुशाक्षतमिश्रं हेमपात्रनिहितं सह रत्नैरर्घ्यमेतदुररीकुरु मातः। जलजद्युतिनाकरेण जाती फलतक्कोललवङ्गगन्धयुक्तैः अमृतैरमृतैरिवातिशीतैः भगवत्या चमनं विधीयताम्। निहितं कनकस्य सम्पुटे पिहितं रत्नपिधानकेन यत् तदिदं जगदम्बतीर्पितं मधुपर्कं जननि प्रगृह्यताम्। एतच्चम्पकतैलमम्बविविधैः पुष्पैर्मुहुर्वासितं न्यस्तं रत्नमये सुवर्णचषके भृङ्गैर्भ्रमद्भिर्वृतं सानन्दं सुरसुन्दरीभिरभितो हस्तैर्धृतं ते मया केशेषु भ्रमरभ्रमेषु सकलेषु अङ्गेषु चालिप्यते। मातः कुङ्कुमपङ्कनिर्मितमिदं देहे तवोद्वर्तनं भक्त्याहं कलयामि हेमरजसा सम्मिश्रितं केसरैः केशानामलकैर्विशोध्य विशदान् कस्तूरिकोदञ्चितैः स्नानं तेन वरत्नकुम्भसहितैः संवासितोष्णोदकैः दधिदुग्धघृतैः समाक्षिकैः सितया शर्करया समन्वितैः स्नपयामि तवाहमादरात् जननि त्वां पुनरुष्णवारिभिः। येलोषीरसुवासितैः सुकुसुमैः गङ्गादितीर्थोदकैः माणिक्यामलमौक्तिकामृतरसैः
स्वच्छैः सुवर्णोदकैः मन्त्रान् वैदिकतान्त्रिकान् परिपठन् सानन्दमत्यादरात् स्नानं ते परिकल्पयामि जननी स्नेहात् त्वमङ्गीकुरु। बालार्कद्युतिदाडिनीय कुसुम प्रस्पर्धि सर्वोत्तमं मातस्त्वं परिधेहि दिव्यवसनं भक्त्या मया कल्पितं मुक्ताभिर्ग्रथितं सुकञ्चुकमिदं स्वीकृत्य पीतप्रभं तप्तस्वर्णसमानवर्णमतुलं प्रावर्णमङ्गीकुरु। नवरत्नमये मयार्पिते कमनीये तपनीयपादुके सविलासमिदं पदद्वयं कृपया देवी तयोर्निधीयताम्। बहुभिरगरुधूपैः सादरं धूपयित्वा भगवति तव केशान् कङ्कतैर्मार्जयित्वा सुरभिभिररविन्दैः चम्पकैश्चार्चयित्वा झटिति कनकसूत्रैः जूटयन् वेष्टयामि। सौवीराञ्जनमिदमम्ब चक्षुषोस्ते विन्यस्तं कनकशलाकया मया यत् तन्यूनं मलिनम् अपि त्वदक्षिसङ्गात् ब्रह्मेन्द्राध्यभिलाषणीयतामियाय। मञ्जीरे पदयोर्निधाय रुचिरां विन्यस्य काञ्चीं कटौ मुक्ताहारमुरोजयोरनुपमां नक्षत्रमालां गले केयूराणि भुजेषु रत्नवलय श्रेणीं करेषु क्रमात् ताटङ्के तव कर्णयोर्विनिधते शीर्षे च चूडामणिम्। धम्मिल्ले तव देवि हेमकुसुमानि आधाय फालस्थले मुक्ताराजिविराजमानतिलकं नासापुटे मौक्तिकं मातर्मौक्तिकजालिकाञ्च कुचयोः सर्वाङ्गुलीषूर्मिकाः कट्यां काञ्चन किङ्किणीर्विनिदधे रत्नावतं संश्रुतौ। मातः पालतले तवाति विमले काश्मीरकस्तूरिका कर्पूरागरुभिः करोमि तिलकं देहेऽङ्गरागं ततः वक्षोजादिषु यक्षकर्दमरसं सिक्त्वा च पुष्पद्रवं पादौ चन्दनलेपनादिभिरहं सम्पूजयामि क्रमात्। रत्नाक्षतैस्त्वां परिपूजयामि मुक्ताफलैर्वारुचिरैरविद्दैः अखण्डितैर्देवीयवादिभिर्वा काश्मीरपङ्काङ्किततण्डुलैर्वा। जननि चम्पकतैलमिदं पुरो मृगमदोपयुतं पटवासकं सुरभिगन्धमिदं च चतुस्समं सपदि सर्वमिदं परिगृह्यताम्। सीमन्ते ते भगवति मया सादरं न्यस्तमेतत् सिन्दूरं मे हृदयकमले हर्षवर्षं तनोति। बालादित्यद्युतिरिव सदा लोहिता यस्य कान्तिः अन्तर्ध्वान्तं हरति सकलं चेतसा चिन्तयैव। मन्दारकुन्दकरवीरलवङ्गपुष्पैः त्वां देवी सन्ततमहं परिपूजयामि।
जातिजपावकुलचम्पककेतकादि नानाविधानि कुसुमानि च तैर्पयामि। मालतीवकुलहेमपुष्पिका काञ्चनारकरवीरकेतकैः कर्णिकारगिरिकर्णिकादिभिः पूजयामि जगदम्ब ते वपुः। पारिजातशतपत्रपाटलैः मल्लिकावकुलचम्पकादिभिः अम्बुजैः सुकुसुमैश्च सादरं पूजयामि जगदम्ब ते वपुः। लाक्षासम्मिलितैः सिताभ्रसहितैः श्रीवाससम्मिश्रितैः कर्पूराकलितैः शिरैर्मधुयुतैः गोसर्पिशालोडितैः श्रीकण्ठागरुगुग्गुलु प्रभृतिभिः नानाविधैर्वस्तुभिः धूपं ते परिकल्पयामि जननी स्नेहात्वमङ्गीकुरु। रत्नालङ्कृतहेमपात्रनिहितैः गोसर्पिशालोडितैः दीपैर्दीर्घतरान्धकारभिदुरैः बालार्ककोटिप्रभैः आताम्रज्वलदुज्ज्वलप्रविलसत् रत्नप्रदीपैस्तथा मातस्त्वामहमादरादनुदिनं नीराजयाम्यर्चकैः। मातस्त्वां दधिदुग्धपायसमहाशाल्यन्नसन्तानिकाः सूपापूपसिताघृतैः सवटकैः सक्षौद्ररम्भाफलैः येलाजीरकहीङ्गुनागरनिशा कुस्तुम्भरी संस्कृतैः शाकैः साकमहं सुधाधिकरसैः सन्तर्पयाम्यर्चयन्। सापूपसूपदधिदुग्धसिताघृतानि सुस्वादुभक्तपरमान्नपुरःसराणि शाकोल्लसन्मरीचिजीरकबाह्निकानि भक्ष्याणि भुङ्क्ष्व जगदम्ब मयार्पितानि। क्षीरमेतदिदमुक्तमोक्तमं प्राज्यमाज्यमिदुमुज्ज्वलं मधु मातरेतदमृतोपमं पयः सम्भ्रमेण परिपीयतां मुहुः। उष्णोदकैः पाणियुगं मुखं च प्रक्षाल्यमाथः कलधौतपात्रे कर्पूरमिश्रेण सकुङ्कुमेण हस्तौ समुद्वर्तय चन्दनेन। अतिशीतमुशीरवासितं तपनीये कलशे निवेशितं पटपूतमिदं जितामृतं शुचिगङ्गाजलमम्ब पीयताम्। जम्वाम्ररम्भाफलसंयुतानि द्राक्षाफलक्षौद्रसमन्वितानि सनारिकेलानि सदाडिमानि फलानि ते देवि समर्पयामि। कूष्माण्डकोशातकी संयुतानि जम्बीरनारङ्गसमन्वितानि सबीजपूराणि सबादराणि फलानि ते देवि समर्पयामि। कर्पूरेण युतैलवङ्गसहितैः तत्कोलचूर्णान्वितैः सुस्वादुक्रमुकैः सगौरखतिरैः सुस्निग्धजातिफलैः मातः कैतकपत्रपाण्डुरुचिभिः ताम्बूलवल्लीदलैः सानन्दं मुखमण्डनार्थमतुलं ताम्बूलमङ्गीकुरु।
लवङ्गादिसमन्वितानि तक्कोलकर्पूरविमिश्रितानि ताम्बूलवल्लीदलसंयुतानि पूगानि ते देवी समर्पयामि। ताम्बूलनिर्जितसुतप्तसुवर्णवर्णं स्वर्णातपूगफलमौक्तिकचूर्णयुक्तं सौवर्णपात्रनिहितं खतिरेण सार्धं ताम्बूलमम्बवदनाम्बुरुहे गृहाण। महति कनकपात्रे स्थापयित्वा विशालान् डमरुसदृशरूपान् बद्धगोधूमदीपान् बहुघृतमततेषु न्यस्य दीपान् प्रकृष्टान् भुवनजननि कुर्वे नित्यमारार्तिकं ते। सविनयमथ दत्त्वा जानुयुग्मं धरण्यां सपदि शिरसि धृत्वा पात्रमारार्तिकस्य मुखकमलसमीपे तेऽम्भसार्थं त्रिवारं भ्रमयति मयि भूयात् ते कृपार्थः कटाक्षः। अथ बहुमणिमिश्रैः मौक्तिकैस्त्वां विकीर्य त्रिभुवनकमनीयैः पूजयित्वा च वस्त्रैः मिलितविविधमुक्तां दिव्यमाणिक्ययुक्तां जननी कनकवृष्टिं दक्षिणां तीर्पयामि। मातः काञ्चनदण्डमण्डितमिदं पूर्णेन्दुबिम्बप्रभं नानारत्नविशोभिहेमकलशं लोकत्रयाह्लादकं भास्वन्मौक्तिकजालिका परिवृतं प्रीत्यात्महस्ते धृतं छत्रं ते परिकल्पयामि शिरसि त्वष्ट्रा स्वयं निर्मितम्। शरदिन्दुमरीचिगौरवर्णैः मणिमुक्ताविलसत्सुवर्णदण्डैः जगदम्बविचित्रचामरैस्त्वाम् अहमानन्दभरेण बीजयामि। मार्ताण्डमण्डलनिभो जगदम्बयोऽयं भक्त्या मया मणिमयो मुकुरोऽर्पितस्ते पूर्णेन्दुबिम्बरुचिरं वदनं स्वकीयम् अस्मिन् विलोकय विलोलविलोचने त्वम्। इन्द्रादयो नतिनतैर्मकुटप्रदीपैः नीराजयन्ति सततं तव पादपीठं तस्मादहं तव समस्तशरीरमेतत् नीराजयामि जगदम्ब सहस्रदीपैः। प्रियगतिरतितुङ्गो रत्नकल्याणयुक्तः कनकमयविभूषः स्निग्धगम्भीरघोषः भगवति कलितोऽयं वाहनार्थं मया ते तुरगशतसमेतो वायुवेगस्तुरङ्गः। मधुकरवृतकुम्भ न्यस्तसिन्दूररेणुः कनककलितघण्टा किङ्किणीशोभिकण्ठः श्रवणयुगलचञ्चत् चामरो मेघतुल्यः जननि तव मुदे स्यान् मत्तमातङ्गयेशः। धृततरतुरगैर्विराजमानं मणिमयचक्रचतुष्टयेन युक्तं कनकमयममुं वितानवन्तं भगवति ते हि रथं समर्पयामि। हयगजरथपत्तिशोभमानं दिशि दिशि दुन्दुभिमेघनादयुक्तं
अतिबहुचतुरङ्गसैन्यमेतत् भगवति भक्तिभरेण तर्पयामि परिघीकृतसप्तसागरं बहुसम्पत्सहितं मयाम्बते विपुलं प्रबलं धरणीतलाभिदं दृढदुर्गं निखिलं समर्पयामि शतपत्रयुतैः स्वभावशीतैः अतिसौरभ्ययुतैः परागपीतैः भ्रमरीमुखरीकृतैरनन्तैः व्यजनैस्त्वां जगदम्ब बीजयामि भ्रमरलुलितलोलकुन्तलाली विगलितमाल्यविकीर्णरङ्गभूमिः हयमतिरुचिरा नटी नटन्ती तव हृदये मुदमातनोतु मातः मुखनयनविलासलोलवेणी विलसितनिर्जितलोलभृङ्गमालाः युवजनसुखकारिचारुलीला भगवति ते पुरतो नटन्ति बालाः भ्रमदलिकुलतुल्यलोल धम्मिल्लभाराः स्मितमुखकमलोद्य दिव्यलावण्यपूराः अनुपमितसुवेशा वारयोषा नटन्ति परभृतकलकण्ठ्यो देवि दैन्यं धुनोतु डमरुडिण्डिमझर्झर झल्लरी मृदुरवद्रगडद्रगडादयः झटिति झाङ्कृतैः बहुदयं हृदयं सुखयन्तु ते विपञ्चीषु सप्तस्वरान् वादयन्त्यः तव द्वारि गायन्ति गन्धर्वकन्याः क्षणं सावधानेन चित्तेन मातः समाकर्णय त्वं मया प्रार्थितासि अभिनयकमनीयैर्नर्तनैर्नर्तकीनां क्षणमपि रमयित्वा चेतयेतत्त्वदीयं स्वयमहमतिचित्रैर्नृत्यवादीत्रगीतैः भगवति भवदीयं मानसं रञ्जयामि तव देवि गुणानुवर्णने चतुराननादयः तदिहैकमुखेषु जन्तुषु स्तवनं कस्तव कर्तुमीश्वरः पदे पदे यत्परिपूजकेभ्यः सद्योऽश्वमेधाधिफलं ददाति तत्सर्वपापक्षयहेतुभूतं प्रदक्षिणं ते परितः करोमि रक्तोत्पला रक्तलता प्रभाभ्यां ध्वजोध्वरेखाकुलिशाङ्किताभ्याम् अशेषवृन्दारकवन्दिताभ्यां नमो भवानी पदपङ्कजाभ्याम् चरणनलिनयुग्मं पङ्कजैः पूजयित्वा कनककमलमालां कण्ठदेशेऽर्पयित्वा शिरसि विनिहितोऽयं रत्नपुष्पाञ्जलिस्ते हृदयकमलमध्ये देवि हर्षं तनोतु अथ मणिमयमञ्चकाभिरामे कनकमयवितानराजमाने प्रसरदगरुधूपधूपितेऽस्मिन् भगवति भवने स्तुतिनिवासः एतस्मिन् मणिकचिते सुवर्णपीठे त्रैलोक्याभयवरदौ निधाय हस्तौ विस्तीर्णे मृदुलतरोतरच्छदेऽस्मिन् पर्यङ्के कनकमये निषीदमातः
तव देवि सरोजचिह्नयोः पदयोर्निर्जितपद्मरागयोः अतिरक्ततरैरलक्तकैः पुनरुक्तां रचयामि रक्तताम्। अथ मातरुषिरवासितं निजताम्बूलरसेनरञ्जितं तपनीयमयैः पट्टके मुखगण्डूषजलं विधीयताम्। क्षणमथ जगदम्बमञ्चकेऽस्मिन् मृदुतलतूलिकया विराजमाने अतिरहसि मुदा शिवेन सार्धं सुखशयनं कुरु तत्र मां स्मरन्ती। मुक्ताकुन्देन्दुगौरां मणिमयमकुटां रत्नताटङ्कयुक्ताम् अक्षस्रक्पुष्पहस्ताम् अभयवरकरां चन्द्रचूडां त्रिनेत्राम् नानालङ्कारयुक्तां सुरमकुटमणि द्योतितस्वर्णपीठां सानन्दां सुप्रसन्नां त्रिभुवनजननीं चेतसां चिन्तयामि। एषा भक्त्या तव विरचिता या मया देवि पूजा स्वीकृत्यैनां सपदि सकलान् मे पराधान् क्षमस्व। न्यूनं यत्तत् तव करुणया पूर्णतामेतु सद्यः सानन्दं मे हृदयकमले तेस्तु नित्यं निवासः। पूजामिमां यः पठति प्रभाते मध्याह्नकाले यदि वा प्रदोषे धर्मार्थकामान् पुरुषोऽभ्युपैति देहावसाने शिवभावमीति। पूजामिमां पठेन्नित्यं पूजां कर्तुमनीश्वरः पूजाफलमवाप्नोति वाञ्छितार्थं च विन्दति। प्रत्यहं भक्तिसंयुक्तो यः पूजनमिदं पठेत् वाग्वादिन्याः प्रसादेन वत्सरात् स कविर्भवेत्। इति श्रीमच्छङ्करभगवतः कृतौ देवी चतुष्षष्टि उपचारपूजास्तोत्रं सम्पूर्णम्।